नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। प्रमुख भारतराष्ट्र व्यवसायी श्री मुकेश अंबानी महोदयः रविवारे गुरुवायूर देवालये दर्शनं कृतवान् अस्ति। देवस्वम् अध्यक्षः डॉक्टर पी विजयन् महोदयः इतर दायित्ववादिनश्च महोदयमिमं स्वीकृतवन्तः। देवस्व अध्यक्षः महोदयमिमम् उपचारपूर्वेण भित्तिचित्रस्य मातृका समर्पितवान्। सार्वजनीन विरामदिनम् इत्यतः विशेषदर्शननियन्त्रणे सति 25 संघाः एव मुकेश महोदयेन साकं दर्शनं कृतवन्तः। गुरुवायूर देवस्वस्य नव आतुरालय निर्माणे 15 कोटी रूप्यकाणां धनादेशं श्री मुकेश अंबानी अध्यक्षं प्रति समर्पितवान्। गजार्थमपि निर्मित आतुरालयस्य अपि साहाय्यं सः वाग्दानं कृतवान् च। स्वस्य अधीनतायां वर्तमानस्य वनतारा वन्यजीवी परिपालन संघस्य मातृकायां गजानां कृते अपि उत्तम परिपालनं दातव्यमिति सः प्रस्थौत्। इंडियन मेडिकल असोसिएशन अथवा IMA संघस्य 68तम राज्य अधिवेशनं कोळिकोड नगरे समापयत्। देशीय अध्यक्षेण डॉक्टर दिलीप भानु महोदयेन योगस्य उद्घाटनं कृतम् आसीत्। IMA संघस्य वार्षिक पत्रिका कोळिकोड सदस्यः श्री MK राघवन सम्मेलनस्य अनुबन्ध प्रकाशित स्मरणिका विधानसभा सामाजिकः श्री तोटतिल रवीन्द्रन महोदयश्च प्रकाशितवन्तौ। विविध IMA शाखेभ्यः पुरस्कारदानानि ददाति स्म। एतत् वर्षीय अध्यक्षस्थाने डॉक्टर MN मेनन महोदयः, मुख्य कार्यदर्शी स्थाने डॉक्टर रॉय R चन्द्रन महोदयश्च चिदौ स्तः। धन्यवादः।